प्रचोदयादु श्रीमन्महागणाधिपतये नमः। सुवर्णदिव्य मन्त्रपुष्पाक्षतान् समर्पयामि। आत्मप्रदक्षिणा नमस्कारान् समर्पयामि। छत्रयामनाथ सर्वोपचारपूजान् समर्पयामि। शङ्करस्मरणमन्त्रहेन भक्तिहरङ्गणात्मयत्पूजितं मया देव परिपूर्णं तमस्तुते। अनया ध्यानावाहन षोडशोपचारपूजाः सर्वात्मकः श्रीमन्महागणपतिदेवता सुप्रीता सुप्रसन्ना वरदो भवतु। सर्वं श्रीमन्महागणपतिदेवतार्पणमस्तु। महागणपतिनमस्तु भवन्तो अप्रवन्तो उत्तरे शुभकर्मण्यभिघ्नमस्तु। महागणपतिप्रसादं शिरसा गृह्णामि। सहस्रवनमादेवी समूलाशताङ्कुर सर्वं महतमे पापं दोर्वात स्वप्रणासनि यज्ञेन महागणपतिं प्रवेशयामि। शोभनाथे क्षेमाय पुनरागमनाय च। तदादौ साध्यर्थं सुत्यर्थं रुद्यर्थमपिदयार्थं च महाजनस्य स्वस्ति पुण्याः वाचनं करिष्ये।